ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद नः शृण्वन्नोतिभिः सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धिया वायुवस्वारश्मिपतयः मरीचात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वायमे सुता महानाम्नीर्महामानाः महसो महसस्वः देवेः पर्जन्यसूवरीः पुत्रवत्वायमे सुता अपास्नुष्टिमपारक्षः अपास्नुष्टिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरजितागुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत शिवानः सन्तमा भवन्तु दिव्या आपवोषधयः सुमृळीका सरस्वती माते व्योमसन्दृशी श्रुतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विदास्यते सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादरि तस्यापाकविशेषेण स्मृतं कालविशेषणं न देवप्रभवात् काचित् अक्षय्या आस्यन्दते यदा तान्नद्योऽभिसमायन्ति सोरुस्सती न निवर्तते एवं नानासमुत्थानाः कालाः संवत्सरग्रश्रिताः अनुशश्च महसश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अनुभिश्च महद्भिश्च समारूढप्रदृश्यते संवत्सरप्रत्यक्षेण नादिसत्त्वप्रदृश्यते पठरो विक्लिदः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगुंहि शिरो नानामुखे कृत्स्नं तदुतलक्षणं कृत्स्नं तदृतलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितन्त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति सुक्रन्ते अन्यद्यजतन्ते अन्यतो विषुरूपे अहने द्यौरिवासी विश्वाहि माया अवशिस्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं
न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यातु एतद्वै संवत्सरस्य प्रियतमगुं रूपं योऽस्य महानद्द उत्पश्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दध्यातु साकञ्जानागुं सप्तदमाहुरेकजं षडुध्यमा ऋषयो देवजा इति तेषामिष्ठानि विहितानि धामसः स्तात्रे रेजन्ते विकृतानि रूपसः को नु मर्या अमेधितः सखा सखायमब्रवीतु जहाको अस्मदीशते यस्तित्याज सखिविदगुं सखायं न तस्य वाच्यपि भागो अस्ति यदीगुं शृणोत्यलकगुं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति ऋतुर्ऋतुनानुध्यमानः विननादाभिधावः षष्टिश्चत्रिगुं शकावल्गाः शुक्लकृष्णौ च साष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमुनादयतेत्यन्यानु अमोघश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूनान्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा आप्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधत संवत्सरेणं कर्मफलं वरुषाभिर्ददतागुं सः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेन आव्यदयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव श्याम्यतच्चास्य चक्षुषि या वै प्रजा भृग्गस्यन्ते संवत्सरात्ता भृग्गस्यन्ते याः प्रतितिष्ठन्ति संवत्सरेताः प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः अक्षिदुःखोत्थितस्यैव विप्रसन्ने कनेनिके आङ्क्ते चाद्घनन्नास्ति ऋभूणा आन्तन्निबोधत कनकाभानि वासागुंसि अहतानि निबोधत अन्नमस्नीतवृज्मीत अहं वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधोन्वन्तोऽभिघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सहददुषेह अपद्वस्तैर्वस्तिवर्णैरिव विशिखासक्कपद्धिनः अक्रुद्धस्य योऽस्यमानस्य क्रुद्धस्येव लोहिनी हेमतच्चक्षुषी विद्यात् अक्ष्णयोः हक्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एतावाच प्रवदन्ति वैद्युतो यान्ति शैशिरीः ता अग्निः पवमाना अन्वैक्षत यः जीविकामपरिपश्यन्नु तस्यैषा भवति इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्मसप्रदा आवृणे अतिताम्राणि वासागुंसि अष्टिवज्रिशतघ्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृक्कच्च न विद्यते दिव्यस्यैका धनुरार्त्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ज्यामसिनः स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षसे
अभ्रवर्णेषु शक्षते एतदेव संयोर्भार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरात्निः शिरवुत्पिपेषा सप्रवर्ग्यो भवतु तस्माद्यः सप्रवर्ग्येण यज्ञेन यजते रुद्रस्य सशिरप्रतिदधाति नैनगुं रुद्र आरुको भवति य एवं वेद अत्योर्ध्वाक्षोतिरश्चातु शिशिरप्रदृश्यते नैव रूपन्न वासा गुंसि न चक्षुप्रतिदृश्यते अन्योन्यन्तु न हि गस्रातः सतस्तद्देवलक्षणं लोहितोक्षिशार्षीस्निः सूर्यस्योदयनं प्रति त्वं करोषिण्यञ्जलिकां त्वं करोषि निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिति तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्रह्मण आप्नोति य एवं वेद स खलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुं सुमतिमतिष्ठतु इयानः कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रः सच्याधमन्तम् उपस्नुहितं रुमणामदध्रामिति एतयैवेन्द्रः सलावृख्या सह असुरान् परिवृच्छति पृथिव्यगुं सुमति तामन्ववस्थितः संवत्सरो दिवञ्च नैव विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति प्रस्यते स्वर्गाल्लोकात् इत्ऋतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अधवोर्ध्वगुंसनिर्वचनाः आरोघो भ्राजपटरपतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्तुहाना अनपस्फुरन्त इति कश्यपोष्ठमः स महामेरुन्न जहाति तस्यैषा भवति यत्ये शिल्पङ्कस्य परोचनावतु इन्द्रियावस्पुष्कलं चित्रभाणु यस्मिन् सूर्या अर्पिताः सप्तसाकं तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति व्रस्ताकर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्याहित्याचार्याः अपश्यमहमेधान् सप्तसूर्यानिति पञ्चकर्णो वास्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रविक एव कश्यप इति उभौ वेदयिते न हि सेकुमिव महामेरुं गन्तुम् अपश्यमहमेतः सूर्यमण्डलं परिवर्तमानम् अपश्यमहमेतः सूर्यमण्डलं परिवर्तमानम् कार्यप्राणत्रातः गच्छन्तमहामेरुम् एकञ्चाजहतं भ्राजपटरपतङ्गानिहणे तिष्ठन्नातपन्ति तस्मादिहतप्त्रितपाः अमुत्रेतरे तस्मादिहतप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पतिभिर्दक्षिणावानु ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्तुहाना अनपस्फुरन्त इति सप्तत्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नाना सूर्याः सप्तहोताररुद्विजः देवा आदित्याये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतून् करोति एतयैवावृता सहस्रसूर्यताया इति वैशम्पायनः
तस्यैषा भवति यद्ध्याव इन्द्रते शतगुं शतं भूमिः उत स्युः नत्वा वज्रं सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादृतूनान्नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टातवोर्ध्वं तेषामेषा भवति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तु सश्चेति क्वेदमभ्रन्निविशते क्वायगुं संवत्सरो मिदः क्वाह क्वेयं देवरात्रि क्व मासा ऋतवस्रिताः अर्धमासा मुहूर्ताः निमेषास्तुष्टिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्रान्यपप्रपद्यन्ते विद्युः सूर्ये समाहिता अनवर्णे इमे भूमि इयं चासौ सरोदसी किग्स्विदत्रान्तराभूतं ये नेमे विधृते उभे विष्णुना विधृते भूमि इति वस्यस्य वेदना इरावती देणुमतिः भूतं सूयवसनी मनुषेदशस्ये व्यष्टब्नाद्रोदसी विष्णवेते दादद्दपृथिवीमवितो मयूखैः किं तद्विष्णोर्बलमाहुः कारेप्थिः किं परायणम् एको यद्दारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणं पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं चतुं लोकं च पुण्यपापानाम् एतत्पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानं मध्यं पवमानं तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युं पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्ता सतो गृहान् कश्यपादिदिताः सूर्याः पापानिघ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यदा पुण्यस्य कर्मणः अपान्यपादके शासः तत्र ते योनिजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अध्यमानाः स्वकर्मभिः अशातिकाक्रिमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद सकल्वैवं विद्ब्राह्मणः दीर्घश्रुत्तमो भवति कस्य पश्यातिथिः सिद्धगमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्ह दीर्घश्रुत्तमः इन्द्रस्य घर्मो अधितिरिति कस्य पप्पस्य को भवति यः सर्वं परिपश्यतीति सौक्ष्म्यातु अधाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेन यसुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोद्यस्मज्जुहुरानमेनः भूयिष्ठान्ते नमवुक्तिं विदेमेति अग्निश्च जातवेदाश्च
सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिरादाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्ठौ वसवः क्षिता इति यदद्वेवाग्नेरश्चिर्वर्णविशेषाः नीलार्चिश्च पीतकाश्चिश्चेति अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्यां प्रभ्राजमाणा व्यवधाताः याश्च वासुकि वैद्युताः रजताः परुषा श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद सहोवाच व्यासपाराशिर्यः विद्युद्वदमेवाहं मृत्युमयीच्छमिति न त्वकामगुं हन्ति य एवं वेद अध गन्धर्वगणाः स्वानभ्राट् अङ्गारिर्बम्बारिः अस्तः सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान् सूर्यवच्चाः कृतिरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्गरो हि नस्ति य एवं वेद गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूविषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अधनिगतवं निगतव्याख्याताः अधनिगतव्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते ये चेमेसिमि विदुषः ये चेमेसिमि विद्विषः पर्जन्या सप्तपृथिवीमभिवर्षन्ति वृष्टिभिरिति ये तयैव विभक्तिविपरीताः सप्तभिर्वातैरुधीरिताः अमून् लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहविः भूमिं पर्जन्या जन्वन्ति दिवं जन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तुप्तासः ब्रह्मणा वीर्यावता शिवानः प्रदिशो दिशः तच्चैयोरावृणीमहे गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्त्वद्विपदे चञ्चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः सहस्रहृदयं भूमिः परं व्योम सहस्रवृतो अश्विना भुज्यूना सत्या विश्वस्य जगतस्पति जाया भूमिः प्रतिर्व्योमा मिथुनन्ता अतुर्यतुः पुत्रो बृहस्पतिरुद्रः सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यतु विषुरूपे अहनेद्यौरिवस्थः विश्वाहि माया अवधस्वतावन्तौ भद्रावां पोषणा विहरातिरस्तु वासात्यौ चित्रौ जगतो निधानौ द्यावा भूमि शरतः सगुं सखायौ तावस्विना रासभा स्वाहवं मे सुबस्पति आगतगुं सूर्यया सह त्युग्रोहभुज्युमस्विनोदमेघे रयिन्न कश्चिन्ममृवाम् अवाहाः तमोहतुर्नौभिरात्मन्वतीभिः अन्तरिक्षपृद्भिरबोधकाभिः तिस्रः क्षपस्त्रिरः तीव्रजद्भिः नासत्या भुज्युमुहतु पतङ्गैः
समुद्रस्य दन्वन्नार्द्रस्य पारे त्रिभिरतैः शतपद्भिः षडश्वैः सवितारं वितन्वन्तम् अनुबध्नाति साम्बरः आपपूरुषं भरश्चैव सवितारे पशो भवतु त्यगुं सुतृप्तं विदित्वैव बहुसोमगिरं वसीम् अन्वेति तुग्रो वक्रियान्तम् आयसोयान् सोमतृप्सुषु ससङ्ग्रामस्तमोऽद्योत्योतः वाचोघापिपाति ततो तद्गोभिस्तवात्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौस्तो अश्विना ते एतेऽध्युपृथिव्योः अहरहर्गर्भं ददाधे तयोरेतौ वस्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ अग्निश्चादित्यश्च रात्रेर्वस्सः श्वेत आदित्यः अन्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ पुत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ उष्मा च निहारश्च वृत्तस्योष्मा वैद्युतस्य निहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रि गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्भणम् यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या उल्भणम् एवमेतस्या उल्भणम् प्रजयिष्णुप्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यः पुण्यस्य वत्सः अध पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषां प्रत्नु अभिरक्षति व्रतं महःसमुद्रं वरुणस्तिरो दधे धीरा इच्छे कुरुद्धनुरेश्वारभं पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतदामो अश्नुते श्रुतास यद्वहन्तस्तः समासत ब्रह्मादेवानाम् असतः सद्येततक्षुः ऋषयः सप्त्रास्त्रिश्च यतु सर्वे त्रयो अगस्त्यश्च नक्षत्रैः सङ्कृतो वसन्नु अदसवितुस्यावा स्वस्यावर्तिकामस्य अमीयरुक्षा निहता सवुच्चा नक्तं ददृशे गृहचिद्दिवेयुः अदब्धानि वरुणस्यौरतानि विशिकाचश्चन्द्रमा नक्षत्रमेति तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदातमं तुरम्भगस्य धीमहि अपागूहत त्वपितातृभीनुं अपागूहत सवितातृभीनुं सर्वान् दिवो अन्धसः नक्तन्तान्यभवन्दृशे अस्त्वस्ना सम्भविष्यामः नाम नामैव नाम मे न पुंसकं पुमाग्यस्त्रस्मि स्थावरोऽस्म्यदजङ्गमः यजे यक्षियष्ठाहे च मया भूतान्ययक्षत पशवो मम भूतानि अणुबन्धोऽस्म्यहं विभुः स्त्रियः सतीः तावु मे पुंस आहुः पश्य दक्षान्वान्न विचेतदन्धः कविर्यः पुत्रः स इमाचिकेता यस्ताविजाना सवितुः पिता सतु अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रीवः प्रत्यमुञ्चतु तमजिह्वा असश्चताम् ऊर्ध्वमूलमवाक्चाकं वृक्षय्यो वेद सम्प्रति न स जातु जनः सद्दध्यातु मृत्युर्मामारयादितिः हसितगुं रुदितं गीतं वीणापनवलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्धि ततो
अत्रस्य गत्रस्य ध्यायतु अस्माज्जाता मे विधूचरन्नु पुत्रो निरुत्या वैदेहः अचेतायश्च चेतनः सतं मणिमविन्दतु सोऽनङ्गुलिरावयतु सोऽग्रीवप्रत्यमुञ्चतु सोऽजिह्वो असश्चतां नैतमृषिं विदित्वा नगरं प्रविशेतु यदि प्रविशेतु मिदौ चरित्वा प्रविशेतु तस्सम्भवस्यौहृतम् आतमग्नेरदन्तिष्ठाम् एकाश्वमेकयोजनम् एकचक्रमेकधुरम् वातध्राजिगतिं विभो न रिष्यति नौ यदते नास्याक्षो यातु सज्जति यच्वेतान् रोहितागुश्चाग्नेः रदे युक्त्वाधितिष्ठति एकया च दशभिश्च स्वभूते एकया दशभिश्च स्वभूते द्वाभ्यामिष्टये विगुंसत्या च त्रिसृभिश्च वहसे त्रिगुंसता च न यद्दिर्वाय विहता विमुञ्चाम् आतनुष्व प्रतनुष्व उद्धमाधमसन्धमाम् आदित्ये चन्द्रवर्णानां गर्भमा देहि यः पुमान् इतः सिक्तगुं सूर्यगतं चन्द्रमसेरसङ्कृधिं वारादञ्जनयाग्रेऽग्निं य एको रुद्र उच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधताम् आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्नये मुरिन्नपासिनः ददन्वेवता इहि मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा केचिन्नये मुरिन्नपासिनः निदन्वेवताम् इमीम् अणुभिश्च महद्भिश्च निगृह्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुकुम् अग्निर्विभ्रास्तिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योऽगुं सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणस्वस्य मेने गौरावस्कन्दिन्नहल्यायै जारां कौशिकब्राह्मणगौतमब्रुवाणाम् अरुणास्वा इहागताः वसवः पृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्रास्वा आस्ताम्ररदाः ताम्रवर्णास्तदासिताः दण्डहस्ता आक्कादग्धतः इतो रुद्राः पराङ्गताः उक्तगस्तानं प्रमाणं च पुरहितां बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रथेनोदकवर्त्मनाम् अप्सुसा इति तद्वयोः उक्तो वेषो वासा गुंसिचां कालावयवानामृतप्रतीज्यां वासात्या इत्यस्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठौ रोहिणो मीमागुंसां चक्रे तस्यैषा भवति वास्रेव विद्युतिति ब्रह्मणबुदरनमसि ब्रह्मणबुदीरनमसि ब्रह्मण आस्तरणमसि ब्रह्मणबुपस्तरणमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु अष्टयोऽन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु अष्टयोनीमष्टपुत्राम् अष्टपत्नीममून् दिवम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु सोत्रमाणं महीमूषु अदितिध्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परीं देवां वप्रैः सप्तभिः परामार्ताण्डमास्यतु सप्तभिः पुत्रैरदितिः उपप्रयेत् पूर्व्यं युगम्
प्रजायै मृत्यवे तत् परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वागुश्चेत्येते इन्द्रश्च विवस्वागुश्चेत्येते हिरण्यगर्भो हगुंसः सुशिषतो ब्रह्मजज्ञानं तदित्पदमिति गर्भप्राजापत्यः अदपुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामापसूनां मम प्राणानादायोदगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामापसूनां मम प्राणानादायास्तङ्गाः असौ य आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामापसूनां मम प्राणैरापूरिष्ठाः असौ योपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामापसूनां मम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपतमसृपताम् इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपतमसृपताम् इमऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपतमसृपताम् अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपमसृपाम् इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपमसृपाम् इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपमसृपाम् ॐ भूर्भुवः स्वः एतद्वो मिथुनं मानो मिथुनगुं रेढ्वम् अदादित्यस्याष्टपुरुषस्य वसूनामादित्यानागुस्ताने स्वदेहसाभाणि रुद्राणामादित्यानागुस्ताने स्वदेहसाभाणि आदित्यानामादित्यानागुस्ताने स्वदेहसाभाणि सतागुं सत्यानाम् आदित्यानागुस्ताने स्वदेहसाभाणि अभिधोन्वतामभिघ्नतां वातवतां मरुताम् आदित्यानागुस्ताने स्वदेहसाभाणि ऋभूणामादित्यानागुस्ताने स्वदेहसाभाणि विश्वेशां देवानाम् आदित्यानागुस्ताने स्वदेहसाभाणि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वदेहसाभाणि ॐ भूर्भुवः स्वः रश्मयो वो मिथुनं मानो मिथुनगुं रेढ्वम् आरोगस्य स्थाने स्वदेहसाभाणि भ्राजस्य स्थाने स्वदेहसाभाणि पटरस्य स्थाने स्वदेहसाभाणि पतङ्गस्य स्थाने स्वदेहसाभाणि स्वर्णरस्य स्थाने स्वदेहसाभाणि ज्योतिषीमतस्य स्थाने स्वदेहसाभाणि विभासस्य स्थाने स्वदेहसाभाणि कश्यपस्य स्थाने स्वदेहसाभाणि ॐ भूर्भुवः स्वः आपो वो मिथुनं मानो मिथुनगुं रेढ्वम् अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्यां प्रव्राजमानानागुं रुद्रानागुस्थाने स्वदेहसाभाणि व्यवदातानागुं रुद्रानागुस्थाने स्वदेहसाभाणि वासुकि वैद्युतानागुं रुद्रानागुस्थाने स्वदेहसाभाणि रजतानागुं रुद्रानागुस्थाने स्वदेहसाभाणि परुषानागुं रुद्रानागुस्थाने स्वदेहसाभाणि
ह्यामानागुं रुद्रानागुस्थाने स्वतेः साभाणि कपिलानागुं रुद्रानागुस्थाने स्वतेः साभाणि अतिलोहितानागुं रुद्रानागुस्थाने स्वतेः साभाणि ऊर्ध्वानागुं रुद्रानागुस्थाने स्वतेः साभाणि अवपतन्तानागुं रुद्रानागुस्थाने स्वतेः साभाणि वैद्युतानागुं रुद्रानागुस्थाने स्वतेः साभाणि प्रव्राजमानीनागुं रुद्राणीनागुस्थाने स्वतेः साभाणि विवदातीनागुं रुद्राणीनागुस्थाने स्वतेः साभाणि वासुकि वैद्युतीनागुं रुद्राणीनागुस्थाने स्वतेः साभाणि रजतानागुं रुद्राणीनागुस्थाने स्वतेः साभाणि परुषानागुं रुद्राणीनागुस्थाने स्वतेः साभाणि श्यामानागुं रुद्राणीनागुस्थाने स्वतेः साभाणि कपिलानागुं रुद्राणीनागुस्थाने स्वतेः साभाणि अतिलोहितीनागुं रुद्राणीनागुस्थाने स्वतेः साभाणि ऊर्ध्वानागुं रुद्राणीनागुस्थाने स्वतेः साभाणि अवपतन्तीनागुं रुद्राणीनागुस्थाने स्वतेः साभाणि वैद्युतीनागुं रुद्राणीनागुस्थाने स्वतेः साभाणि ॐ भूर्भुवः स्वः रूपाणि वो मिथुनं मानो मिथुनगुं रेढ्वम् अदाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेः साभाणि जातवेदस उपदिश्यस्य स्थाने स्वतेः साभाणि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेः साभाणि अजिराप्रभव उपदिश्यस्य स्थाने स्वतेः साभाणि वैश्वानरस्यापरदिश्यस्य स्थाने स्वतेः साभाणि नर्यापस उपदिश्यस्य स्थाने स्वतेः साभाणि पङ्क्तिरादस उदग्दिश्यस्य स्थाने स्वतेः साभाणि विसर्पिन उपदिश्यस्य स्थाने स्वतेः साभाणि ॐ भूर्भुवः स्वः दिशो वो मिथुनं मानो मिथुनगुं रेढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिशि विसर्पी नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिशि विषादी नरकः तस्मान्नः परिपाहि इन्द्रघोषावो आयस्मिन् सप्तवासवा इन्द्रियाणि च तक्रतवित्येते इन्द्रघोषावो वसुभिः पुरस्तादुपधदताम् मनोजवसो वप्युत्रुभिर्दक्षिणत उपधदतां प्रचेतावो रुद्रैः पश्चादुपधदतां विश्वकर्मा व आदित्यैरुत्तरत उपधदतां त्वष्टावो रूपैरुपरिष्टादुपधदतां संज्ञानं वः पश्चादितिम् आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्योऽधिवीं चन्द्रमादिक्षु नक्षत्राणि स्वलोके एवा ह्यग्ने एवा हि वायो एवा हि इन्द्रम् एवा हि पूषन् एवा हि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धियां वायवस्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवेर्भुवनसुवरीः पुत्रवत्वायमे सुता महानाम्निर्महामानाः महसो महसस्वः देवेः पर्जन्यसुवरीः पुत्रवत्वायमे सुताम् अपास्नुष्टिमपारक्षः अपास्नुष्टिमपारक्षम् अपास्नुष्टिमपारघम् अपा आघ्रामपचावर्तिम् अपदेवीरितोहितां वज्रं देवीरजितागुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदेशतां भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरसेनाः
प्रतिष्ठागुं शतदाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशे योपां पुष्पं वेदां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेदाम् आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेदाम् आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेदा योपामायतनं वेदाम् आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेदाम् आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेदाम् योपामायतनं वेदाम् आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदाम् आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेदाम् योपामायतनं वेदाम् आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेदाम् आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेदाम् योपामायतनं वेदाम् आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेदाम् आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेदाम् योपामायतनं वेदाम् आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेदाम् आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेदाम् योऽप्सुनावं प्रतिष्ठितां वेदाम् प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनुक्ताम् अपागुं रसमुदयगुं सन्नं सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः तं वो गृह्णाम्युत्तममिति इमे वै लोका अपागुं रसः ते मुस्मिन्नादित्ये समाभृताः जानुदग्निमुत्तरवेधें खात्वा अपां पूरयित्वा गुल्पदग्नम् पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्गस्तीर्यां तस्मिन् विहायसे अग्निं प्रणीयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभितयेत अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुस्विति एतद्दस्म वा आहुः सिन्धिलाः कमग्निञ्चिनुते सत्रयमग्निञ्चिन्वाणः संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नासिकेतमग्निञ्चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्रियमग्निञ्चिन्वाणः ब्रह्म प्रत्यक्षेण कमग्निञ्चिनुते
वैश्वसुजमग्निं चिन्वाणः शरीरं प्रत्यक्षेण कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वाणः इमान् लोकान् प्रत्यक्षेण कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वाण इति य एवासौ यतश्चामतश्चाविति पाति तमिति यो अग्नेर्मिथूया वेधा मिथुनवान् भवति आपो वा अग्नेर्मिथूयाः मिथुनवान् भवति य एवं वेधा आपो वा इदमासं सलिलमेव स प्रजापतिरेकपुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्ततां युदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनोक्तां कामस्तदग्रे समवर्तताधि मनसो रेतप्रथमै यदासीतु सतो बन्धुमसति निरविन्दन्नु ऋतिप्रतीस्या कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेद स तपोतप्यतां स तपस्तप्त्वा शरीरमधूनुतां तस्य यन्मागुं समासीतु ततोरुणाकेतवो वातरशना ऋषयमुदतिष्ठन्नो ये नखाः ते वैखानसाः ये वालाः ते वालकिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीतुं मम वैत्मुग्मागुंसां समभूतु नेत्यब्रवीतुं पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातं भूत्वोदतिष्ठतु तमब्रवीतुं त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति स इत आदायापः अञ्जलिना पुरस्तादुपादधातु एवाह्येवेति तत आदित्य उदतिष्ठतु सा प्राचीदिको अधारुणकेतुर्दक्षिणत उपादधातु एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणाधिको अधारुणकेतुः पश्चादुपादधातु एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीधिको अधारुणकेतुरुत्तरत उपादधातु एवाहीन्द्रेति ततो वा इन्द्रमुदतिष्ठतु सोदीचीधिको अधारुणकेतुर्मध्य उपादधातु एवाहि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्धिको अधारुणकेतुरुपरिष्टादुपादधातु एवाहि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सरसश्चोदिष्ठन्नु गन्धर्वाप्सरसश्चोदतिष्ठन्नु सोर्ध्वाधिको या विप्रुषो विपरापतन्नु ताभ्योऽसुरा रक्षागुं चिपिशाश्चोदतिष्ठन्नु तस्मात्ते पराभवन् विप्रद्बोहिते समभवन् तदेषाभ्यनोक्ताम् आपो हयद्बृहतीर्गर्भमायन्नु दक्षं दधाना जनयन्ति स्वयंभुं तत इमेद्य सृज्यन्त सर्गाः अद्भ्यो वा इदगुं समभूः तस्मादिदगुं सर्वं ब्रह्म स्वयंविति तस्मादिदगुं सर्वगुं शिथिलमिवा ध्रुवमिवा भवतु प्रजापतिर्वा वततु आत्मनात्मानं विधाय तदेवानुप्राविशतु तदेषाभ्यनोक्तां विधाय लोकान् विधाय भूतानि विधाय सर्वा प्रदिशोदिशश्च प्रजापतिप्रथमजारुतस्याम् आत्मनात्मानमपि संविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्यां तदेवानुप्रविशति य एवं वेद चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युतो स्तनयुत्नुर्वृष्टिः तान् वेवावरुन्धे आतपतिवर्षा गृह्णाति आतपतिवर्ष्या गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवच्छस्या आपः
मुकत एव ब्रह्मवच्चसमवरुन्धे तस्मान्मुकतो ब्रह्मवच्चसितरः कोऽप्यागृह्णाति तद्दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो ददाति तस्माद्दक्षिणोऽर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तिर्गृह्णाति तावुत्तरत उपदधाति ओजसा वा एता वहन्तिरिवोद्गतिरिव आकूजतिरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोद्धवोजस्वितरः सम्भार्या गृह्णाति तामद्य उपदधाति इयं वै सम्भार्याः अस्यामेव प्रतितिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपदधाति असौ वै पल्वल्याः अमुष्यामेव प्रतितिष्ठति दिक्षोपदधाति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वातरशनार्षयो चिन्वन् तस्मादारुणकेतुकः तदेशाभ्यनुक्ता केतवो अरुणासश्चां ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधाय समिति शतसश्चैव सहस्रश्च प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद जानुदग्निमुत्तरवेदें कात्वा अपां पूरयति अपागुं सर्वत्वायां पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वा अस्ति यावदेततो यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेवमेधमवरुन्धे अदो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धिया इति वायुवस्वारश्मिपतयः लोकं पृणच्छिद्रं पृणां यास्तिस्रः परमजाः इन्द्रघोषावो वसुभिरेवाह्येवेति पंचशतय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं पृणया द्वितीयामुपदधाति पञ्चपदा वै विराटु तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद अग्निं प्रणीयोपसमाधाय तमभितयेत अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्विति अदहस्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निरित्यनुषङ्गं मन्यामहे नानावा एतेषां वीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वाणः कमग्निं चिनुते सावित्रमग्निं चिन्वाणः कमग्निं चिनुते नासिकेतमग्निं चिन्वाणः कमग्निं चिनुते चातुर्होत्रियमग्निं चिन्वाणः कमग्निं चिनुते वैश्वसुजमग्निं चिन्वाणः कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वाणः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वाण इति वृषा वा अग्निः वृषाणो सग्गुस्पालयेतु हन्येत आस्य यज्ञः तस्मान्नानुसज्यः सोत्तरवेदसु क्रतुषिन्वीताम् उत्तरवेद्याहिज्यश्चीयते प्रजाकामश्चिन्वीताम् प्राजापत्यो वा येषो अग्निः प्राजापत्या प्रजावान् भवति य एवं वेद पशुकामश्चिन्वीतां
संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निञ्चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वीताम् आपो वै वृष्टिः पर्जन्यो वर्षको भवति य एवं वेद आमयावी चिन्वीताम् आपो वै भेषजमेवास्मै करोति सर्वमायुरेति अभिशरगश्चिन्वीतां वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति शृणुत येनं तेजस्कामो इशस्कामः ब्रह्मवक्षसकामः स्वर्गकामश्चिन्वीताम् एतावद्वा वा आस्ति यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वरुषति न दावेतु अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सु पोत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसन स्नायात् गुह्यो वा एषो अग्निः एतस्याग्नेरनति दाहाय न पुष्करपर्णानि हिरण्यं वा दितिष्ठेतु एतस्याग्नेरनभ्यारोहाय न कूर्मस्यास्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निञ्चिनुते य उचैनमेवं वेद इमानुकं भुवनाशेषधेमां यन्द्रश्च विश्वेश देवाः यज्ञञ्च नस्त्वन्वञ्च प्रजाञ्च आदित्यैरिन्दः सह शेषधातु आदित्यैरिन्दः सगनो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डे भवजमामुहुः सुखादेन्दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरम् मरीषयस्वायम्भुवाः ये शरीराण्यकल्पयन्नो ते देहं कल्पयन्तु मा च तेख्यास्मतीरिषतु उत्तिष्ठतमास्वप्ताम् अग्निमिच्छध्वं भारताः राज्ञः सोमश्च तुप्तासः ओ सूर्येण सयुजोषसः युवासुवासाः अस्ताचक्राणवद्वारां देवानां पूरयोध्यां तस्यागुं हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगुं पुरन्मयीं ब्रह्मां पुरगुं हिरण्मयीं ब्रह्मां विवेशापराजितां पराङ्गेत्यज्यामयीं पराङ्गेत्यनासिकीं यः चामुत्तचान्वेति विद्वान् देवासुरानुभयानुं यत्कुमारी मन्त्रयते यद्योषद्यत्प्रतिव्रता अरिष्ठै यत्किञ्च क्रियते अग्निस्तदनुवेधति अश्रुतासश्रुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माश्च ऋषिभिर्धात् वृष्णिभिम् अपेतवीतविषसत्पतातः ये त्रस्तपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्तवसानमस्मै नृमुणन्तु नृपात्वर्यः अकृष्टाये च कृष्टजाः कुमारीषु कनीनीषु जारिनीषु च ये हिताः रेतः पीता आण्डपीताः अंगारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्म विलभं पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसम् कामप्रयवनं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं पुत्रानापो देवीरिहाहिता
विशीर्ष्णीं रुद्रशीर्ष्णीं च अपेतो निरृतिगुं हतः परिबादग्श्वेतकुक्षं निजगगुं सबलोदरं सतान् वाच्यायया सह अग्नेनाशय सन्दृशः ईर्ष्यासूये बुभुक्षां मन्युङ्कृत्याञ्च धीधिरे रथेन किगुं सुखावताम् अग्नेनाशय सन्दृशः पर्जन्याय प्रघायतां दिवस्पुत्राय मीढुषे स नो यवसमिच्छतु इदं वच पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोतां मयो भूर्वातो विश्वकृष्णस्य स्त्वं त्वस्मे मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुविप्लावोषधीर्देव गोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यः पुरुषीणां पुनर्मामयित्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमां पुनर्द्रविणमयितुमां यन्मेद्यरेत पृथिवीमस्कानो यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वर्चसे यन्मे रेत प्रशिष्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अद्यस्तिरोधा जायतां तव वैश्रवणः सदा तिरोदेहि सपत्नान्नः ये अपोष्ण्यन्ति केचन त्वाष्ट्रे मायां वै श्रवणः रदगुं सहस्रवन्धुरं पुरश्चक्रगुं सहस्रास्त्रम् आस्तायाहिनो बलिं यस्मै भूतानि बलिमावहन्ति धनं गावो हस्तिहिरण्यमस्वानो असामसुमतौ यज्ञयस्यां श्रियं बिभ्रतोन्नमुखीं विराजं सुदर्शने च चक्रौञ्चे च मैनाके च महागिरौ शतद्वाट्टारगमन्तां सगुंहार्यन्नकरं तवाम् इति मन्त्राहं कल्पोतवोर्ध्वं यदि बलिगुं हरेतु हिरण्यनाभये वितुदवे कौबेरायायं बलिः सर्वभूताधिपतये नम इति अदबलिगुं हृत्वोपतिष्ठेतां क्षत्रं वै श्रवणः ब्राह्मणा वयग्स्मः नमस्ते अस्तु मामाहिगुंसीः अस्मात् प्रविश्यान्नमद्धीतिम् अधतमग्निमादधीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भुवः स्वः सर्वेषां लोकानामाधिपत्ये सीधेति अधतमग्निमिन्धीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधा भूस्वाहां तिरोधा भुवः स्वाहां तिरोधा स्वस्वाहां तिरोधा भूर्भुवः स्वस्वाहां यस्मिन्नस्य काले सर्वा आहुतिर्होता भवेयुः अभिब्राह्मणमुखीनां तस्मिन्नह्नः काले प्रयुञ्जीतां परस्वप्तजनाद्वेपि मास्म प्रमाद्यन्तमाध्यापयेतु सर्वार्धा सिद्ध्यन्ते य एवं वेदां क्षुद्यन्निदमजानतां सर्वार्धा न सिद्ध्यन्ते यस्ते विघातुको भ्रातां ममान्तर्हृदये स्थितः तस्मा इममग्रपिण्डं जुहूति समेर्धान्मा विवधीतुं मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहीं समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वतीं माते व्योमसन्दृशीं
संवत्सरमेतद्व्रतञ्चरेतु द्वौ वा मासौ नियमः समासेन तस्मिन् नियमविशेषाः त्रिसवणमुदकोपस्पर्शी चतुर्दकालपाणवक्षः स्यात् अहरहर्वा वैक्षमस्नीयातु औदुम्बरीभिः समिद्भिरग्निं परिचरेतु पुनर्मामयत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिर्द्विक्कार्यं कुर्वीताम् असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणाहेतिव्रतहोमाः प्रवर्घ्यवदादेशः अरुणाक्ष आण्डऋषयः अरण्ये धीरन्नं भद्रं कर्णेभिरिदित्वे जपित्वा महानाम्नीभिरुदकगुं सग्गस्पर्शां तमाच आर्यो दध्यात् शिवानस्यन्तमेत्योषधीरालभते सुमृडीकेति भूमिम् एवमपवर्घे धेनुर्दक्षिणां कगुं संवासक्षक्षौमम् अन्यद्वा शुक्लं यथा शक्तिवाम् एवग्गस्वाध्यायधर्मेण अरण्येधीतं तपस्वी पुण्यो भवति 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 ॐ भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धस्य वाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः।